शिष्यन्त्यधि विश्वम् एकद्योरे विक्रयो मृण्मूल्यत्वम् तव रे प्रियवाक्यानि शिष्यन्त्यधि विश्वम् अन्येषामधरेभ्यो दत्त्वा संगीतम् न्यस्य चिह्नं किञ्चित् जगतो याहि परम् एकद्योरे विक्रयो मृण्मूल्यत्वम् तव रे प्रियवाक्यानि शिष्यन्त्यधि विश्वम् ला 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 यदा भाव्यं कण्ठत् लक्ष्यं मार्गे तलतां भाव्यं तत् युक्ता सन्मित्रं वियुक्तं यदा भाव्यं कण्ठत् लक्ष्यं मार्गे तलतां भाव्यं तत् युक्ता सन्मित्रं वियुक्तं विरहोऽयं दूरत्वं द्वैषणिके वैवश्यं भविता भेदा सहित तत्कोऽपि किमर्थं तरम्पं यद्वा वहते धारा सम्मिलते नूनं धारा सामहमाना जगतो याहि परम् एकद्योरे विक्रयो मृण्मूल्यत्वं तव रे प्रियवाक्यानि शिष्यन्त्यधि विश्वम् ला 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 आसीना जवनी पृष्ठे गौरी श्यामा दामां धृत्वा सा मनसोऽस्ते मे आसीना जवनी पृष्ठे गौरी श्यामा दामां धृत्वा सा मनसोऽस्ते मे दामेयं छिन्दानो बन्धोऽयं भिन्दानो स्वल्पायामाशिष्टाय तात सविधं तरं बन्धोऽनतमस्तकिं आसीनोऽसि त्वं गौर्या योजय नेत्रे जगतो याहि परम् एकद्योरे विक्रयो मृण्मूल्यत्वं तव रे प्रियवाक्यानि शिष्यन्त्यधि विश्वम् अन्येषामधरेभ्यो दत्त्वा सङ्गीतम् न्यस्य चिह्नं किञ्चित् जगतो याहि परम् एकद्योरे विक्रयो मृण्मूल्यत्वं तव रे प्रियवाक्यानि शिष्यन्त्यधि विश्वम् ला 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 धन्यवाद. व्हेरी गुड.